श्रीपरमात्मने नमः गुरुवायुपुराधीशं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं हरिः ॐ नमः हरिः ओं श्रीमन्नारायणीयमु श्री तृतीयस्कन्धपरिच्छेदमु पदवदशकमु सृष्टिभेदवर्णनमु वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्थास्नूनि भूर्ह मयानि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधांसृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत्स सर्जमनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणी तावत्प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि चहाविरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपम् रुद्रम् विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदा कृतिरुद्रसङ्घः सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजासृजतपश्चरमङ्गलाये त्याचष्ट तं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्रा गिराः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन्भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणाच्चतुरानोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्याम् च मानुषकुलानि विवर्धयन्स्त्वम् गोविन्दमारुतपुरेश निरुन्धिरोगान् श्रीहरये नमः